कान्तं कारणकारणमादिमनादिं कालमनाभासं कालिन्दीगतकालीयशिरसि मुहुर्नृत्यन्तं नृत्यन्तं कालं कालकलातीतं कलिताशेषं कलिदोषघ्नं कालत्रयगतिहेतुं प्रणमत गोविन्दं परमानन्दम्। सुप्रभातं, सर्वेभ्यो नमः। प्रिय विद्यार्थिनः, सांख्यकारिकायां भवन्तः गतकक्षायां विशेषाणां विषये अविशेषाणां विषये च ज्ञातवन्तः। तत्र एतत् ज्ञातं विशेषाः स्थूलाः भवन्ति, तेषां पृथक् पृथक् अनुभवः भवति, किन्तु अविशेषाः सूक्ष्मपदार्थाः भवन्ति। शब्दस्पर्शरूपरसगन्धविषये एतत् सर्वम् उच्यते। तेषां स्वरूपं सूक्ष्मतया एव भवति, पुनश्च पृथक् पृथक् तानि तन्मात्राणि न अनुभूयन्ते इति। इदानीम् अग्रे आचार्येण कथ्यते, पश्यन्तु अत्र, सूक्ष्मा माता पितृजाः सह प्रभूतैस्त्रिधा विशेषाः स्युः। सूक्ष्मास्तेषां नियता माता पितृजा निवर्तन्ते। अत्र आदौ अन्वयं पश्यन्तु। सूक्ष्माः अर्थात् सूक्ष्मदेहाः, महदादि सूक्ष्मपर्यन्तं लिङ्गशरीराणि। सूक्ष्माः माता पितृजाः प्रभूतैः सह विशेषाः त्रिधा। अत्र एकविधं, द्विविधं, त्रिविधम् एवं त्रिप्रकारकम् अत्र विभाजनं कृतं। सूक्ष्मशरीराणि, स्थूलशरीराणि, महाभूतैः निर्मितम् एतत् सर्वमपि संसारं यद्वयं पश्यामः। तर्हि एतैः सह विशेषाः भेदाः त्रिधा भवन्ति, त्रिप्रकारकाः भवन्ति। अत्र मया दर्शितं कथम् एकं, द्वयं, त्रयम् अथवा प्रथमं, द्वितीयं, तृतीयम् एवं भवन्तः पश्यन्तु। एतेषां त्रयाणां मध्ये सूक्ष्मशरीराणि कथं भवन्ति? तर्हि उक्तं सूक्ष्माः नियताः। पुनश्च स्थूलशरीराणि कथं भवन्ति? तर्हि उक्तं माता पितृजाः निवर्तन्ते। स्थूलशरीराणि नश्यन्ति, किन्तु सूक्ष्मशरीराणि नित्यानि भवन्ति इति अत्र सूचितं। तर्हि अत्र प्रायः विषयवस्तु भवन्तः पश्यन्ति चेत् सरलतया एव सर्वं सूचितं वर्तते। त्रिप्रकारकाः भेदाः भवन्ति, अर्थात् न न्यूनाः नापि अधिकाः। तत्र प्रथमविशेषः सूक्ष्मा इति। सूक्ष्मदेहाः एते कथं भवन्ति? एते परिकल्पिताः भवन्ति। परिकल्पिता नाम अनुमानगम्या, प्रत्यक्षयोग्याः न भवन्ति। वयं सूक्ष्मशरीरं द्रष्टुं न शक्नुमः इति। सूक्ष्मशरीरं विना सुख दुःखादिभोगं स्थूलशरीरं न कर्तुं शक्नोति। अतः सूक्ष्मानि शरीराणि अनुमितानि भवन्ति एव। महदादिसूक्ष्मपर्यन्तम् 18 पदार्थविनिर्मितं सूक्ष्मशरीरं भवति इति। अग्रे एतद्वयं विभाजनमपि द्रक्ष्यामः। अत्र मया लिखितमपि महदादिसूक्ष्मपर्यन्तम्। इदानीं पुनरपि तत् रेखाचित्रं स्मरन्तु, यत्र अस्माभिः लिखितम् आसीत् प्रकृतिः, तस्य प्रथमविकारः महत्, ततः अहङ्कारः, ततः मनः, पञ्चज्ञानेन्द्रियाणि, पञ्चकर्मेन्द्रियाणि, पञ्चतन्मात्राः। तर्हि अत्र एतावत्पर्यन्तं लिङ्गशरीरस्य तत्त्वानि भवन्ति। अर्थः महदादिसूक्ष्मपर्यन्तं लिङ्गशरीरम् इति। अनन्तरम् उक्तं द्वितीयो विशेषः। द्वितीयो विशेषः
माता पितृजाः अर्थात् स्थूलशरीराणि स्थूलदेहाः षाट्कौशिकशरीराणि। एतस्मिन् विषये इतोपि एतत् भवद्भिर्ज्ञातव्यं। मातृतः लोमलोहितमांसानि जायन्ते, पितृतस्तु स्नायु अस्थि मज्जानः एवं षट्कोशाः भवन्ति। तर्हि द्वितीयो विशेषः भवद्भिः दृष्टः। तृतीयः विशेषः अर्थात् तृतीयः भेदः कः? प्रभूतैः सह प्रभूतैः अर्थात् प्रकृष्टानि महान्ति भूतानि तैः सह अर्थात् घट पट वृक्षः पर्वत एवं एतैः सह यत्किमपि एतत् सर्वमपि पाञ्चभौतिकं स्थूलं दृश्यते तत्सर्वमपि अत्र तृतीय विभाजने भवति। अतः उक्तम् एवं भेदाः त्रिधा त्रिप्रकारकाः भवन्ति। तर्हि किं ज्ञातं? सूक्ष्मशरीरम् एको विषयः, स्थूलशरीरम् अपरः विषयः, महाभूतानि च तृतीयो विषयः। महाभूतसमुदाये सर्वेपि महाभूतविकाराः गृह्यन्ताम्, तथा चात्र घटपटादीनां तदवच्छिन्नाकाशादीनाम् अपि निवेशः कर्तव्यः। तर्हि ज्ञातम् एतस्मिन् पश्यन्तु संसारस्य सर्वेपि पदार्थाः समाविशन्ति। तर्हि एवं भेदाः त्रिप्रकारकाः। सम्प्रति अत्र किमपि अन्यत् कथ्यते। किं? स्थूलसूक्ष्मशरीरयोः भेदं कथयति ईश्वरकृष्णः। किं? सूक्ष्मदेहाः नियताः अर्थात् नित्याः, सृष्टिप्रारम्भमादाय प्रलयकालपर्यन्तं स्थायिनः एवं भवन्ति सूक्ष्मदेहाः नित्याः, किन्तु मातापितृजा निवर्तन्ते, स्थूलशरीराणि नश्यन्ति। एतेषां नाशविषये अपि उक्तं। शरीराणां तिस्रः गतयः भवन्ति नाशस्य। रसान्ताः भवन्ति, भस्मान्ताः भवन्ति, विडन्ताः वा जायन्ते। इदानीं चित्रे दर्शयामि एतत् सर्वमपि। तर्हि एतत् ज्ञातं सरलतया अत्र आचार्येण गूढविषयः प्रोक्तः, भवन्तः अवगतवन्तः स्युः इति अहं चिन्तयामि। अत्र पश्यन्तु, इदानीं चित्रे भवताम् इतोपि स्पष्टता भवेत्। आदौ अत्र किमुक्तं? त्रिधा विशेषाः। नित्यानित्यभेदेन अत्र विभाजनं वर्तते। अतः एतत् पश्यन्तु। सूक्ष्मदेहाः प्रथमो विशेषः, मातापितृजाः षाट्कौशिकाः स्थूलदेहाः द्वितीयो विशेषः, प्रकृष्टानि भूतानि घटपटवृक्षपर्वतादयः सर्वेपि पदार्थाः अत्र समाविशन्ति तृतीयो विशेषः। अतः किं ज्ञातं? त्रिधा विशेषाः भेदाः। अग्रे सूक्ष्मशरीरं लिङ्गशरीरं, तर्हि 18 पदार्थविनिर्मितं भवति। 18 तत्त्वानि कानि? तर्हि अत्र सूचितानि। महत्, अहङ्कारः, मनः। महत् अर्थात् बुद्धिः। इदानीं पञ्चज्ञानेन्द्रियाणि, पञ्चकर्मेन्द्रियाणि, पञ्चतन्मात्राणि। तर्हि अत्र 15 अभवन्। 1 2 3 एतानि योजयामश्चेत् 8 भवन्ति। पुनः एतानि योजयामश्चेत् 13 भवन्ति। अत्र पुनः 5 योजयामश्चेत् 18 भवन्ति। एवं 18 तत्त्वानि लिङ्गशरीरे भवन्ति इति। स्थूलशरीरं
षाट्कौशिकं शरीरं मातापितृजः भवति। अत्र मातृपक्षतः किं लभ्यते? लोमलोहितमांसानि। तर्हि पश्यन्तु, 1 2 3। पितृतः तु स्नायु अस्थि मज्जा। तर्हि 4, 5, 6 एवं षाट्कौशिकं भवति स्थूलशरीरम्। तर्हि अत्र स्पष्टता स्यात् इति अहं चिन्तयामि। संक्षेपेण एकदा हिन्द्या अपि सूचयामि। यहाँ पर नित्य और अनित्य की दृष्टि से ये 3 प्रकार के भेद बताए हैं। इसमें कहा है कि एक सूक्ष्म शरीर होता है। इस स्थूल शरीर के अंदर जो सूक्ष्म शरीर है, उसी के कारण स्थूल शरीर जो है वह कार्यरत होता है, गतिमान होता है। इसीलिए हम उस सूक्ष्म शरीर का अनुमान करते हैं, वो प्रत्यक्ष योग्य नहीं होता। तो एक तो हुआ यह 18 तत्वों वाला सूक्ष्म शरीर, जिसमें 18 तत्व कौन से हैं? तो महदादि सूक्ष्म पर्यंतम। सूक्ष्म अर्थात यहाँ तन्मात्रा तक। महत, अहंकार, मन, ज्ञानेन्द्रिय, कर्मेंद्रिय और 5 तन्मात्राएं, इनको सबको जोड़ देंगे तो 18 तत्व हो जाते हैं। तो सांख्य दर्शन में सूक्ष्म शरीर में कितने तत्व माने गए हैं? 18। अन्य दर्शनों में किंचित भिन्न विचार है, इसीलिए इसे याद रखिएगा, 18 तत्व। अब यह जो सूक्ष्म शरीर है, इसके अलावा एक स्थूल शरीर चाहिए, क्योंकि सूक्ष्म शरीर भी एकाकी किसी कार्य को करने में समर्थ नहीं है। इसीलिए माता पिता से प्राप्त एक स्थूल शरीर होता है, और इसमें भी माता और पिता से भिन्न भिन्न तत्वों की प्राप्ति होती है। ये तत्व है लोम लोहित मांस, जो कि माता से प्राप्त होते हैं, और स्नायु अस्थि मज्जा, जो कि पिता से प्राप्त होते हैं। तो इस प्रकार से ये हुआ दूसरा भेद। और तीसरा भेद है 5 महाभौतिक। यह जो पूरा जगत है, इनसे उत्पन्न होने वाले सभी पदार्थ, जिनमें हमने उदाहरण के रूप में यहाँ दिखाया घट पट वृक्ष पर्वत इत्यादि, तो इन सबका ग्रहण उसमें कर लिया जाता है। तो इस प्रकार ये भेद जो हैं ये बताए गए हैं। और इसमें जो विशेष बात कही है वह यह है कि ये जो 18 तत्वों से निर्मित सूक्ष्म शरीर है, यह नित्य है, स्थायी है, और यह प्रत्येक चेतन तत्व के साथ रहता है, और सृष्टि के आरंभ से लेकर प्रलय काल तक विद्यमान रहता है। नित्य जन्म मरण के चक्र में पड़ता है और नित्य नवीन रूप को धारण करता है। और यह इसका नवीन रूप क्या होता है? यह शरीर षाट्कौशिक शरीर को धारण करता है। अब जैसा मैंने कहा कि यह जो माता पिता से प्राप्त शरीर है, यह नष्ट होने वाला होता है, नश्वर है, और इसका जो है मृत्यु काल में नाश हो जाता है। इसीलिए कहा माता पितृजहा निवर्तन्ते, वे नष्ट हो जाते हैं। यही इनका भेद है, नित्य का और अनित्य का। ये कैसे हैं? षाट्कौशिक शरीर अनित्य है। अब यहाँ जो एक और बात मैं कहना चाहती थी कि यह जो नाश होता है, यह भी 3 प्रकार से होता है। इसीलिए कहा है शरीराणां तिस्रः गतयः रसान्ताः भस्मान्ताः विडन्ताः च। रसा बोलते हैं पृथ्वी को, अर्थात पृथ्वी भावम आपन्नाः रसान्ताः, भस्मान्ताः दग्धाः भवन्ति, शरीराणि दग्धानि भवन्ति। विडन्ताः, विडन्ताः अर्थात विष्ठारूपेण एतेषां परिणतिः जायते। कथं विडालः गृध्र श्वादयः खादन्ति, अतः लिखितमत्र विडन्ताः एवं। तर्हि एवं गतिः भवति अन्ततः एतस्य स्थूलशरीरस्य। तर्हि एषः मुख्यभेदः भवद्भिः ज्ञातः अस्यां कारिकायाम् इति अहं चिन्तयामि। अग्रे सूक्ष्मशरीरविषये इतोपि विशेषेण आचार्येण किमपि कथ्यते
तद्वयं अग्रिमे पाठे पश्यामः। सर्वेभ्यः धन्यवादाः।